कनकदारास्तोत्रम् अंगं हरेः पुलकभूषणमाश्रयन्ती भृङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृता किल विभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः अंगं हरेः पुलकभूषणिमाश्रयन्ती भृङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृता किल विभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः मुक्ता मुहुर्विदधती वदने मुरारेः प्रेमत्रपाप्रणिहितानि कथानि मालादृशोर्मधुगरीवमघेद्बलेया सा मे श्रियं दिशतु सागरसम्भवायाः मुक्ता मुहुर्विदधती वदने मुरारेः प्रेमत्रपाप्रणिहितानि कथानि मालादृशोर्मधुगरीवमघेद्बलेयो सा मे श्रियं दिशतु सागरसम्भवायाः आमीलिदाशमधिगम्य मुदा मुकुन्दम् आनन्तकन्तमनिमेषं रङ्गतन्त्रम् आकेकरस्थितकनीनिकभक्ष्ममनेत्रं भूत्यै भवेन्मम भुजङ्गशयाङ्गनायाः आमीलिदाक्षम् अधिगम्य मता मुकुन्दम् आनन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनीनिकपक्ष्मनेत्रं भूत्यै भवेन्मम भुजङ्गशयाङ्गनायाः बाह्वन्तरे मधुचिदश्रितकौस्तुभेया हारावलीव हरिनीलमयी विभाति कामप्रतापगभतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयायाः कालाम्बुतालिललितो रसिकैटभारेः ताराधरे स्मृतिया तडितङ्गदेव माधुः समस्तजगतामहनीयमूर्तिः भद्राणि मेति सतु भार्गवनन्दनायाः प्राप्तं पतं प्रमतः खलु यत्र भावात् माङ्गल्यबाजिमधुमादिनि मन्मतेन मय्यापदेत्तदिह मन्त्रमीक्षणार्थं मन्दालसं च मकरालय कन्यकायाः विश्वामरेन्द्रपदविप्रमदानदक्षम् आनन्दहेतुरतिकं मुरविद्विषोऽपि ईशन्निशीततु मयि क्षणममीक्षणार्थम् इन्दीवरोदरसहोदरमिन्दिरायाः इष्टो विशिष्टमतयोऽपि ययादयार्द्रदृष्ट्या त्रिविष्टपपतं सुलभं लभन्ते दृष्टिप्रहृष्टकमलोदर दीप्तिरिष्टां पुष्टिं कृषीष्ट मम पुष्करविष्टरायाः तत्यादयानुभवनोऽत्र विणाम्बुधारा मस्मिन्न किञ्चन विहङ्गशिशौ विषण्णे दुष्कर्म कर्ममवनीय शिराय दूरं नारायणप्रणयिनी नयनाम्बुवाहः कीर्देवतेति गरुडध्वज सुन्दरीति चाकम्बरीति शशिकेशकरवल्लभेति कीर्देवतति गरुडध्वज सुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संसिताया तस्यै नमः श्रीभुवनैककुरोस्तरुण्यै श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूदै रत्यै नमोऽस्तु रमणीयगुणार्णवायै शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नाळीकनिबाननायै नमोऽस्तु दुःखोततिजन्मभूम्यै नमोऽस्तु सोमामृतसोदरायै
नमोऽस्तु नारायणवल्लभायै नमोऽस्तु हेमाम्बुजपीडिकायै नमोऽस्तु भूमण्डलनायिकायै नमोऽस्तु देवादिदयापरायै नमोऽस्तु सार्गायुतवल्लभायै नमोऽस्तु देवी भृगनन्दनायै नमोऽस्तु विष्णोरुरसिस्थितायै नमोऽस्तु लक्ष्मी कमलालयायै नमोऽस्तु दामोदरवल्लभायै नमोऽस्तु कान्ते कमलेक्षणायै नमोऽस्तु बुद्ध्यै भुवनप्रसूद्यै नमोऽस्तु देवादिभिरर्चितायै नमोऽस्तु नन्दात्मजवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानविभवानि सरोरुहाक्षि त्वद्वन्दनानि दुरिताहरणोद्यतानि मामेव मादरनिशं कलयन्तु मान्ये त्वद्वन्दनानि दुरिताहरणोद्यतानि मामेव मादरनिशं कलयन्तु मान्ये यत्कटाक्षसमुपासनानवधिः सेवकस्य सकलार्थसम्पतः सन्तनोति वचनाङ्गमानसैः त्वां मुरारिहृदयेश्वरीं भजे यत्कटाक्षसमुपासनाविधिः सेवकस्य सकलार्थसम्पतः सन्तनोति वचनाङ्गमानसैः त्वां मुरारिहृदयेश्वरीं भजे सरसिजनिलये सरोजहस्ते धवळतरां शुगकन्दमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरि प्रसीद मह्यं सरसिजनिलये सरोजहस्ते धवळतरां शुगकन्दमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरि प्रसीद मह्यं दिक्कस्तभिकनककुम्भमुखावसृष्ट स्वर्वाहिनी विमलचारुजलाप्लुताङ्गीं प्रातर्नमामि जगतां जननीमशेष लोकातिनाथगृहिणीम् अमृताप्तिपुत्रीं कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गैः अवलोकय माम् अकिञ्चनानां प्रथमं पात्रमकृतमं तयायाः प्रथमं पात्रमकृत्रिमं तयायाः स्तुवन्ति ये स्तुतिभिरमीभिरन्वहं त्रयीमयीं त्रिभुवनमातरं रमां गुणाधिका गुरुतरभाग्यभागिनः पवन्ति ते भुवि बुधभाविताशयाः. கனகதாரா சோஸ்திரம் முற்றும்.